எப்படி இந்த காலேஜு யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராமை இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்க்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவ. अथ सप्तमाष्टके चतुर्थोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। असर्जिवक्वा वक्वा रथ्ये रथ्ये यथा यथाजौ आजौ धिया धिया मनोता मनोता प्रथमः प्रथमो मनीषी मनीषीति मनीषी दशस्वसारः स्वसारो अधि अधिसानौ सानो अव्ये अव्ये जन्ति अजन्ति वह्निं वह्निं सदहनानि सदानान्यच्छ अच्छेत्यच्छ वीति जनस्य जनस्य दिव्यस्य दिव्यस्य कव्यैः कव्यैरधि अधि सुवानः सुवानो नाहुष्येभिः नहुष्येभिरिन्दोः इन्दुरितीन्दोः प्रयः यो नृभिः नृभिरमृताः नृभिर्नृभिः अमृतो मर्त्येभिः मर्त्येभिर्मर्मृजानः मर्मृजानोऽभिः अविभिर्गोभिः अविभिरित्यविभिः गोभिरद्भिः अद्भिरित्यद्भिः वृषा वृष्णे वृष्णे रोरुहपत् रोरुहपदंशुः अंशुरस्मै अस्मै पवहमानः पवहमानो रुषात् रुषादीर्ते ईर्ते पयाः पयो गोः गोरिति गोः सहस्रमृक्वा ऋक्वा पथिभिः पथिभिर्वचोपित् पथिभिरिति पथिभिः वचोविदध्वस्मभिः वचोविदिति वचःवित् अध्वस्मभिः सूराः अध्वस्मभिरित्यध्वस्मभिः सूरो अन्वम् अन्वं वियाति यातीति याति रुजा दृढा दृढा चेत् चिद्रक्षसाः रक्षसः सदा अंसि पुनानः पुनान इन्दो इन्द ऊर्णुहि इन्दो इति इन्दो ऊर्णुहि विवाजान् वाजानिति वाजान् वृश्चोपरिष्टात् उपरिष्टात् तुजता तुजता वधेन वधेन ये अन्ति अन्ति दूरात् दूरात् उपनायम् उपनायमे एषाम् उपनायमित्योपनायम् येषामित्ये एषाम् स प्रत्नवत् प्रत्नवन्नव्यासे प्रत्नवदिति प्रत्नवत् नव्यासे विश्ववार विश्ववारसूक्ताय विश्ववारेति विश्ववार सूक्ताय पथः सूक्तायेति सूक्ताय पथः कृणिः कृणिः प्राचाः प्राच इति प्राचाः ये दुःशः आसः दुःशः आसो वनुषा दुःसः आसगिति दुःसः आसः वनुषा बृहन्ताः बृहन्तस्तान् तांस्ते ते अश्याम अश्याम पुरुकृत् पुरुकृत् पुरुक्षो पुरुकृतिति पुरुकृत् पुरुक्षो इति पुरुक्षो ये वा पुनानः पुनानो अपः अपस्वाहा स्वा अर्गाः गा अस्मभ्यम् अस्मभ्यम् तोका तोका तनयानि तनयानि भूरि भूरीति भूरि षण्णाः नः क्षेत्रम् क्षेत्रमुरु। उरुज्योतींषि ज्योतींषि सोम सोमज्योक् ज्योन्नाः नः सूर्यम् दृशये रिरीहि परि सुबानो हरिः हरिरंशुः अंशुः पवित्रे रथाः रथो न सर्जि सनये हियानः इति हियानः आपच्छ्लोकम् श्लोकमिन्द्रियम् इन्द्रियम् पूयमानः प्रति देवान् अजुषत प्रयोभिरिति प्रजाभिः अच्छा ऋचक्षाः ऋचक्षा असरत् ऋचक्षा इति नृचक्षाः असरत् पवित्रे नाम दधानः कविरस्य अस्य योनाविति योनौ सीदन् होते एव सदाने होते वेति होता इव स्वदाने चमूषु उपे ईमग्मन् ऋषाजः सप्त विप्राः इति विप्राः प्रसो मेधाः सुमेधा गातुवित् सुमेधा चते सुमेधाः गातुविद्विश्वते एवः गातुविदिति गातुवित् विश्वते एव सोमाः विश्वते एव इति विश्वते एवः सोमः पुनानः सदा येति नित्यमिति नित्यम् भुवद्विश्वेषु काव्येषु रन्तानो अनुजनान् यतते पञ्च धीराः इति धीराः तवत्ये ते सोम पवमान निन्ये विश्वे देवास्त्रयाः त्रया एकादशास इत्ये एकादशासाः दश स्वधाभिरधि अधिसानौ सानो अव्ये मृजन्ति त्वा नद्यः सप्त यह्वीरिति यह्वीः तान्नो नु सत्यम् पवमानस्यास्तु अस्तु यत्र विश्वे कारवः सन्नसन्तेति संनसन्त ज्योतिर्यत् यदह्ने अगृह्णोत् लोकम् ओङ्गित्योङ् लोकम् प्रावहत् आवन्मनुम् दस्यवे करभीकम् अभीकमित्यभीकम् परिसद्मे एव पशुमान्ति सद्मे वेद सद्म इव पशुमान्ति होता पशुमन्तीति पशुमन्ति होता राजा न सत्यः समितिर्जानः समितिरिति साम् इतिः इयानजिति ईजानः सोमः पुनानः कलशान् अयासीत् सीदन् मृगो न महिषः महिषो वनेष्विति वनेषु साकमुक्षो मर्जयन्त साकमुक्षजति साकम् उक्षाः मर्जयन्त स्वसा आरो दश धीरस्य धीतयो धनुत्रीरिति धनुत्रीः हरिः पर्यद्रवत् अद्रवज्जाः सूर्यस्य द्रोणम् ननक्षे अत्याः अत्यो न वाजीति वाजी सम्मातृभिः मातृभिर्न मातृभिर्ते मातृभिः न शिशोः शिशुर्वावशानः वावशानो वृषा दधन्वे पुरुवारो अद्भिः पुरुवारजते पुरुवाराः अद्भिरित्यद्भिः मर्यो न योषामभि अभिनिष्कृतम् निष्कृतं यन् निष्कृतमिति निष्कृतं यन् सङ्गच्छते गच्छते कलशा उस्रिजाभिरित्युस्रिजाभिः उत प्रपिप्ये पिप्य ऊधाः ऊधरघ्न्या आजा इन्दुर्धाराभिः। धाराभिः सदते सुमेधाः सुमेधाजिते सुमेधाः मूर्धानं गावः पजासा चमूषु चमूष्वभि अभिश्रीणन्ति श्रीणन्ति वसोभिर्न वसोभिरिति वसोभिः न निक्तैः निक्तैरिति निक्तैः सनाः नो देवेभिः पवमान रदेन्दो इन्दो रजिम् इन्दो इतीन्दो रजिमश्विनम् वावशान इति वावशानः रथिरायत आमुशति उशति पुरन्धिरस्मद्र्यक् पुरन्धिरिति पुरन्धिः अस्मद्र्या अगादावने आदावने दावने वसूनामिति वसूनां नूनाः नो रजिमुप उपहमास्व मास्व नृवन्तम् पुनानः नृवन्तमिति नृवन्तम् पुनानो वाताप्यम् विश्वचन्द्रमिति विश्वचन्द्रम् प्रवन्दितुः वन्दितुरिन्दो इन्दो तारी इन्दो इति इन्दो तार्यायुः आयुः प्रातर्मक्षो धिया वा सुर्जगम्यात् अधियत् यदस्मिन् अस्मिन् वाजिनी एव शुभाः वाजिनी वेति वाजिनी इव शुभस्पर्धन्ते धियाः धियः सूर्येण न विशाः विष इति विशाः अपो वृणानः पवते कवीयन् व्रजम् कवियन्निति कवियन् व्रजन्न न पशुवर्धनाय मन्म पशुवर्धनायेति पशुवर्धनाय मन्मेति मन्म द्विताव्योर्वन् व्योर्वन्निति विऊर्वन् अमृतस्य धाम स्वर्विदे भुवनानि स्वर्विदयति स्वविदे भुवनानि प्रथन्ते प्रथन्त यः पिन्वानाः स्वसहरे न गावाः ऋतायन्तीरभिऋतयन्तीरित्यृतयन्तीः अभिवावश्रे इन्दुमितीन्दुम् परियत् यत्कविः काव्या भराते शूराः शूरो न रथाः रथो भुवनानि विश्वा विश्वेति विश्वा देवेषु यशाः यशो मर्ता आय भूषन् दक्षा आय राजः पुरुभूषु नव्याः पुरुभूष्विति पुरुभूषु नव्य इति नव्याः सृजे जातः श्रिय आणिः निरीयाय याय श्रियम् वजाः वजो जरितृभ्यो दधाति जरितृभ्य इति जरितृभ्यः दधातीति दधाति श्रियम् वसानाः अमृतत्वमायन् अमृतत्वमित्यामृतत्वम् आयन् भवन्ति सत्या समिथा मितद्रौ समिथेति संइथा मितद्रापिते मिताद्रौ इषमोर्जम् ऊर्जमभि अभ्यर्ष हर्षाश्वम् अश्वम् गामुरु उरुज्योतिः ज्योतिः कृणिः मत्सि देवानिति देवान् विश्वानिः हि सुषः तानि सुसहेति सुसः तानि तुभ्यम् पवमान बाधासे सोम शत्रूनिति शत्रून् कनिक्रन्ति हरिः हरिरासृज्यमानः सृज्यमानः सीदन् वनस्य जठरे पुनानः पुनानः नृभिर्यतः यतः कृणुते निर्निजम् गाः निर्निजमिति निरम् गा अतः अतो मतेः मतेर्जनयत जनयत स्वधाभिरिति स्वधाभिः हरिसृजानः पथ्या अमृतस्य ऋतस्येयर्ति वाचामृते वनावम्। देवो देवानां गुह्यानि नामाभिः आविष्कृणोति बर्हिषि प्रवाचयति प्रावाचे अपामिवेत्यपाम् इव इदोर्मयाः ऊर्मयस्तर्तुराणाः प्रमानीषाः मनीषा ईरते सोममच्छ अच्छेत्यच्छ नमस्यन्तिरुप उपः च यन्ति सं च आ च विशन्त्युषतीः उषन्तमित्युषन्तम् तं मर्मृजानं महिषं न सानौ अंशुं दोहन्त्युक्षणं गिरिष्ठामिति गिरिस्थां तं वापशानं मतयः सदन्ते त्रितो बिभर्ति वरोहणं समुद्रयते समुद्रे इष्यन् वाचामुपवक्तेव होतुः उपवक्तेवेत्योपवक्ता इव होतः पुनानः इन्दो इति इन्दो विश्य स्या मनीषामिति मनीषाम् इन्द्रश्च च यत्क्षजातः सौभागाय सुवीर्यस्य पतहजः सुवीर्यस्येति सुवीर्यस्य पतहजस्याम स्यामेति स्याम प्रसेनानीः सेनानीः शूराः सेनानीरिति सेनानीः शूरो अग्रे रथानां गव्यन्नेति यदि हर्षहते अस्य सेना सेनेति सेना भद्रान् कृण्वन्निन्द्रहवान् सखिभ्यः इन्द्रहवानिति इन्द्रहवान् सखिभ्य आसोमाः सखिभ्य इति सखिभ्यः आसोमाः सोमो वस्त्रा रभसानि दत्त इति दत्ते समस्य अस्य हरिं हरायो मृजन्त्यश्वहयैः अश्वहयैरणीषितम् अश्वहयैरित्यश्वहयैः अनीषितं नमोभिः अनीषितमित्यनीषितं नमोभिरिति नमाभिः आतिष्ठति रथमिन्द्रस्य सखा विद्वान् येन सुमतिं याति सुमतिमिति सुमतिं यात्यच्छ अच्छेत्यच्छ सनाः नो देवदेवता आते पवस्व देवता आतगिते देवता आते पवस्व महे सोमप्सरहसे सरास इन्द्रपानाः इन्द्रपानगिते इन्द्रपानाः कृण्वन्नपः अपो वर्षयन् द्यामुत उते माम् इमामुरोः उरोराणाः आनाः नो परिवस्या पुनानः पुनानगिते पुनानः अजे एतये हतये अहतये पवस्व स्वस्तये सर्वता आहतये सर्वता आतये बृहते सर्वता आतय इति सर्वता आतये बृहतयते बृहते ततोषन्ति उषन्ति विश्वे विश्वा इमे सखा आयस्तत् तदहम् वश्मि पवमान सोमेति सोमः पवते जनिता मतीनां जनिता दिवो जनिता पृथिव्याः इति पृथिव्याः जनिताग्नेः अग्नेत्यहनिता जनिता सूर्यस्य जनिता जनितेन्द्रस्य इन्द्रस्य जनिता जनितोत उत विष्णोः विष्णोरिति विष्णोः ब्रह्मा देवानां पदवीः कवीनां पदवीरिति पदवीः कवीनां ऋषेः विप्राणां महिषो मृगाणामिति मृगाणां श्येनो गृध्राणां स्वधेतिः स्वधेतिर्वनानां स्वधेतिरिति स्वधेतिः वनानां सोमः पवित्रमति अत्ये एति एति रेभन्निति रेभन् प्रावि एविपद् अविविपद्वाचः वाच ऊर्मिम् न सिन्धोः सिन्धुर्गिराः गिरः सोमाः सोमः पवमानो मनीषा इति मनीषाः अन्तः पश्यन् अन्तरित्यन्तः पश्यन् वृजनेमा इमा वहराणि अवाराण्यातिष्ठति आतिष्ठति तिष्ठति वृषभो गोषु जानन्निति जानन् समत्सरः पृत्सु वन्वन् पृत्स्विते पृत्सु वन्वन्नवातः अवातः सहस्रारेता अभि सहस्रारेता इति सहस्ररेताः अभिवाजम् वाजः मर्ष हर्षेत्यर्ष इन्द्र आयेन्दो इन्दो पवमानः इन्दो इति इन्दो पवमानो मनीष्या अंशोरूर्मिम् ऊर्मिमि ईरज गा ईशन्यन्निति ईशन्यन् परिप्रियः कलशे देववातः इन्द्र आय देववातगिति देववातः इन्द्र आय सोमाः सोमोरण्याः रण्यो मदा आय मदाजेति मदा आय सहस्राधारः शतवाजः सहस्राधारगिति सहस्राधारः शतवाजगिन्दोः शतवाजगिति शतवाजः इन्दुर्वाजी वाजीन न सप्तिः सवहना जिगातीति जिगाति स पूर्व्यो वसुविज्जायमानः वसुविदिति वसुवित् जायमानो मृजानो अप्सु दोदुहानः अप्सु इत्यप्सु दुदुहानो अद्रौ अद्रावित्यद्रौ अभिषस्तिपा भुवानस्य अभिषस्तिपा इत्यभिषस्तिपाः भुवानस्य राजा विदत् गातुम् ब्रह्माणे पूयमानः इति पूयमानः त्वजा हि हिनाः नः पितरः सोम पूर्वे कर्माणि चक्रुः पवमान धीरा इति धीराः वन्वन्नवातः अवातः परिधीन् परिधीनिति परिधीन् अपो ऊर्नु वीरेभिरश्वैः अश्वैर्मघवा भव मघवेति मघवा भवानः न जटिनः यथापहवताः अपहवथा मनावे वयोधा अमित्रः वयोधा इति वयोधाः अमित्रः वहरिवोवित् अमित्रहेत्यामित्रः वरिवोविद्धविष्मान् वरिवोविदिति वरिवः विद् हविष्मानिति हविष्मान् एवापहवस्व पवस्व द्रवीणम् तथा आन इन्द्रे सन्तिष्ठ तिष्ठ जनयायूधानि आयूधानीत्यायूधानि पवस्व सोम मधुमान् ऋतावा मधुमानिति मधुमान् ऋतावापः ऋतवे अपो वसानः वसानो अधि सानो अव्ये इत्यव्ये अवद्रोणानि द्रोणानि घृतवान्ति सीद घृतवन्तीति घृतवन्ति सीद मदिन्तः मत्सरः मदिन्तामजते मदिन्तामः मत्सरजन्द्रपानाः इन्द्रपानगिते इन्द्रपानाः वृष्टिं दिवः शतधा आरः पवस्व शतधा आरजति शतधा आरः पवस्व सहस्रसाः सहस्रसा वा आदयुः सहस्रसाजति सहस्रसाः वाजयुर्देववीतौ वाजयुर्ते वाजयुः देववीतापिति देववीतौ सिन्धुभिः कलशे सिन्धुभिरिति सिन्धुभिः कलशे वावशानः समुस्रियाभिः उस्रियाभिः प्रतिरन्नाः प्रतिरन्निति प्रतिरन् न आयुः आयुरित्यायुः एषस्यः स्य सोमाः सोमो मतिभिः पुनानः मतिभिरिति मतिभिः। पुनानोत्याह अत्यो न वाजी वाजी तरहति तरतीत् इतरातीः अरातीरित्यरातीः पयो न दुग्धम् दुग्धमदीतेः अदीतेरिशिरम् इशिरमुर्वीव उर्वीव गातुः उर्वी इवेत्युरु इव गातुः सुयमाः सुयमो न सुयमगिते सुयमाः न वोळ्हा वोळ्हेति वोळ्हा स्वायुधः सोदृभिः स्वायुधजति सु आयुधः सोदृभिः पूयमानः सोदृभिरति सोदृभिः पूयमानोभिः अभ्यर्ष हर्ष गुह्यम् गुह्यम् चारु चारु नाम नामेति नाम अभिवाचम् वाजम् सप्तिरिव श्रवस्या सप्तिरिवेति सप्तिः इव श्रवस्याभि अभिवायुम् वाजमभि अभिगाः गादे एव देव सोम सोमेति सोम शिशुम् जज्ञानम् हर्यतम् हर्यतम् बृहजन्ति मृडन्ति शुम्भन्ति शुम्भन्ति वह्निम् वह्निम् मरुताः मरुतो गणेन गणेनेति गणेन कविर्गीर्भिः गीर्भिः काव्येन गीर्भिरिति गीर्भिः काव्येन कविः कविः सन् सन् सोमः सोमः पवित्रम् पवित्रपति अत्येति एति रेभन् रेभन्निति रेभन् ऋषिमनायः ऋषिमना इत्यृषिमनाः यदृषिकृत् ऋषिकृत् स्वर्षाः ऋषिकृदित्यऋषिकृत् स्वर्षाः सहस्राणीथः स्वस्सा इति स्वः सहस्राणीथः पदवीः सहस्राणीथ इति सहस्राणीथः पदवीः कवीनाम् पदवीरिति पदवीः कवीनामिति कवीनाम् तृतीयम् धाम धाम महिषः महिषः सिषा आसन् सिषा आसन् सोमाः सिषा आसन्निति सिषा आसन् सोमो विराजम् विराजमनो विराजमिति विराजम् अनुः राजति राजति स्तुप स्तुपिति स्तुप चमोषच्छेनः चमोसदिति चमोसद् श्येनः शकुनः शकुनो विभृत्वा गोविन्दुः विभृत्वेति विभृत्वा गोविन्दुर्द्रप्सः गोविन्दुरिति गोविन्दुः द्रप्स आयुधानि आयुधानि बिभ्रात् बिभ्रतिति बिभ्रात् अपामूर्मिम् ऊर्मिम् सचहमानः समुद्रम् समुद्रम् तुरीयम् तुरीयम् धाम धाम महिषः महिषो विभक्ति विभक्तीति विभक्ति मर्यो न शुभ्रः शुभ्रस्तन्वम् तन्वम् मृजानः मृजानोत्याह अत्यो न श्रुत्वा सनजे सनजे धनानाम् धनानामिति धनानाम् वृषे एव यूथा वृषेवेति वृषा इव यूथा परिकोशम् कोशमर्षन् हर्षन् कणिकृतत् शम्भोः शम्भोराविवेश आविवेश विवेशेति विवेश वस्वेन्दो इन्दो पवमानः इन्दो इति इन्दो पवमानो महोभिः कनिक्रदत् महोभिरिति महाभिः कनिक्रदत् परिवाराणि वाराण्यर्ष हर्षेत्यर्ष क्रीळन् शम्भोः शम्भोरावीश आवीश विषपूयमानः पूयमान इन्द्रम् इन्द्रम् ते रसाः रसो मदिरः मदिरो महमत्तु ममत्विति ममत्तु प्रास्य अस्य धाराः धारा बृहतीः बृहतीरसृक्रन् असृक्रन्नक्तः अक्तो गोभिः गोभिः कलशान् कलशान् आविवेश आविवेश विवेशेति विवेश सामः कृण्वन् कृण्वन् सामन्याः सामन्यो विपश्चित् पश्चित् क्रन्दन् विपश्चिदिति विपश्चित् क्रन्दन्नेति एत्यभि अभिसख्योः सख्युर्न न जापिम् जापिमिति जापिम् अपघ्नन्ने एषि अपघ्नन्नित्यपघ्नन् एषि पवमान शत्रून् शत्रून् प्रियाम् प्रियान्न न जारः जारो अभिगीतः अभिगीत इन्दोः अभिगीतगित्यभिगीतः इन्दुरितेन्दुः सीदन्वने एषु वने एषु शकुनः शकुनो न पत्वा पत्वा सोमः सोमः पुनानः। पुनानः कलशेषु सत्ता सत्तेति सत्ता आते ते रुचाः रुचः पवहमानस्य सोम योषे एव यन्ति योषेवेति योषा इव यन्ति सुदुघाः सुधाराः सुदुघा इति सुदुघाः सुधारा इति सुधाराः। हरिराणीतः आनीतः पुरुवाराः आनीत इत्यानीतः पुरुवारो अप्सु पुरुवार इति पुरुवाराः अप्सुजिक्रदत् अप्स्वित्यप्सु अजिक्रदत् कलशे देवयूनामिति देवयूनाम् अस्य प्रेषा हेमना पूयमानो देवो देवेभिः समः अवृक्तरसम् रथमिति रसम् सुतः पवित्रम् पर्येति एति रेभन् मितेव सद्म मितेवेति मिता इव सद्म पशुमान्ति होता पशुमन्तीति पशुमन्ति होतेति होता भद्रा वस्त्रा समन्या वसारः वसारो महान् कविर्निवचनानि शंसन् निवचनानीति निवचनानि शंसन्निति शंसन् आवच्यस्व चम्बोः पूयमानो विचक्षणो जागृभिः विचक्षण इति विचक्षणः जागृभिर्देववीतौ देववीताविति देववीतौ समप्रियः ऊङ्गित्योऽङ् प्रियो मृज्यते सानो अव्ये यशस्तारो यशसाम् यशस्तारजति यशः तारः यशसां क्षैतो अस्मे इत्यस्मे अभिस्वार स्वरधन्वा पूयमानो यूयं वा आतस्वस्तिभिः सदा आनः प्रगायत गायताभि अभ्यर्चाम अर्चाम देवान् सोमं हिनोत महते धनाय स्वादुः पवाते अतिवारम् वारमव्यम् अव्यमासीदाति आसीदाति सीदाति कलशं देवयोर्नाः देवयोरिति देवायोः नयति नः इन्दुर्देवानाम् देवानामुप उपसख्यम् सख्यमायन् आयन् सहस्रधारः आयन्नित्यायन् सहस्राधारः पवते सहस्राधार इति सहस्रधारः पवते मदायेति मदाय नृभिस्तवा आनः नृभिर्नृभिः स्तवा आनो अनुधाम धाम पूर्वमगन् अगन्निन्द्रम् इन्द्रम् महते सौभागायेति सौभागाय स्तोत्रे राजे हरिः हरिरर्ष हर्षा पुनान इन्द्रम् मदाः मदो गच्छतु ते भरायेति भराय देवैर्या आहि याहि सरथम् राधाः सरथमिति सरथम् राधो अच्छा यूयम् वा आतस्वस्तिभिः सदा आनः प्रकाव्यम् काव्याभूषणे एव ब्रुवाणः उशने वेत्युशना इव ब्रुवाणो देवो देवानाम् जनीमा विभक्तीति विभक्ति महिव्रतः शुचिबन्धुः महिव्रत इति महिव्रतः शुचिबन्धुः पावकः शुचिबन्धुरिति शुचिबन्धुः पावकः पदा वराहो अभ्येति एति रेभन्निति रेभन् प्रहंसासाः हंसासस्त्रिबलम् मन्युम् मन्युमच्छ अच्छामाद् अमादस्तम् अस्तम् वृषागणा अयासुः वृषागणा इति वृषगणाः अयासुरित्यायासुः आङ्गोष्या पवमानम् सखायो दुर्मर्षम् साकम् दुर्मर्षमिति दुर्मर्षम् साकम् प्रवादन्ति वदन्ति वानम् वानमिति वानम् सरंहते रंहत उरुगायस्य ज्योतिम् उरुगायस्येत्योरुगायस्य ज्योतिम् वृथा क्रीळन्तम् विमते न गावाः इति गावाः परेण सङ्गृह्णुते कृणुते तिग्मशृङ्गो दिवा तिग्मशृङ्गजते तिग्मशृङ्गः दिवा हरिः हरिर्ददृशे नक्तम् रुद्रजित्रुद्रः इन्दुर्वाजी वाजी पवते गोण्यो ओघा इन्द्रे गोण्यो ओघा इति गोण्यो ओघाः इन्द्रे सोमः सह इन्वन् मदायेति मदा आय हन्ति रक्षो बाधाते पर्यरातीः अरातीर्वरेवः कृण्वन् वृजनस्य राजा राजेति राजा अथ धाराजा मध्वा पृचानस्थिरः तिरो रोमा पवते अद्रिदुग्धः दुग्धः इन्दुरिन्द्रस्य सख्यम् जुषाणो देवो देवस्य मत्सरो मदायेति मदा आय अभिप्रियाणि पवते पुनानो देवो देवान् स्वेन रसेन पृञ्चन्निति पृञ्चन् इन्दुर्धर्माणि ऋतुथा वसानः ऋतुथेत्यृतुथा वसानो दश क्षिपाः क्षिपो अव्यत सानौ अव्ये इत्यव्ये वृषा शोनो अभिकनिक्रतद्गाः अभिकनिक्रतदित्याभिकनिक्रतत् गा नदयन्नेति एति पृथिवीमुत उत द्यामिति द्याम् इन्द्रस्येव वग्नुः इन्द्रस्येवेतीन्द्रस्य इव वग्नुराशृण्वे शृण्व आजौ प्रचेदयन् प्रचेतजन्निति अर्षति वाचमेमाम् येमाम् इमामितीमाम् रसायः पयसा पिन्वहमान ईरयन्नेषि मधुमन्तमिति मधुमन्तम् अंशुमित्यंशुम् पवामानः सन्तनिमेषि सन्तनिमिति सन्तनिम् एषि कृण्वन्निन्द्राय सोम परिषिच्यमानः परिषिच्यमानः एवा पवस्व मदिरो मदा आयो रग्राभस्य नमयन् उदग्राभस्येत्योदग्राभस्य नमयन् वधस्नैरिति वधस्नैः परिवर्णम् वर्णम् भरामाणो रुषन्तम् गव्युर्णाः नो अर्ष परि सोम सिक्त इति सिक्तः जुष्ट्वीनाः इन्दो सुपथा इन्दो इति इन्दो सुपथा सुगानि सुपथेति सुपथा सुगान्युरौ सुगानीति सुगानि पुरो पवस्व परिवांसि कृण्वन्निति कृण्वन् घनेव विश्वग् घनेवेति घना इव विश्वग्दुरितानि विघ्नन् दुरितानीति दुहितानि विघ्नन्निति विघ्नन् अधि स्नुना धन्व सानौ अव्ये इत्यव्ये वृष्टिन्नाः नो अर्ष दिव्याम् जिगत्नुमिळा आवतीं शङ्कयीम् इळा आवतीमिति इळा आवतीं शङ्कयीं जीरदा आणुम् शङ्कयीमिति शाङ्कयीं जीरदा आणुमिति जीरदा आणुम् स्तुके एव वीता स्तुके वेदि स्तुका इव वीता धन्वा विजिन्वन् बन्धून् विचिन्वन्निति विचिन्वन् बन्धून् इमान् अवहरान् अवारान् इन्दो वायोन् इन्दो इति इन्दो वायोनिति वायोन् ग्रन्थिन्न न विश्य स्य ग्रथितं पुनानः पुनानऋजुम् ऋजुम् च गातुम् वृजिनम् च सोम सोमेति सोम अत्यो न क्रतः क्रतो हरिः हरिरासृजानः सृजानो मर्याः मर्यो देव देवधन्वा धन्वपस्त्यावान् पस्त्यावानिति पस्त्यवान् जुष्टो पदा आय मदा आय देवता आते इन्दो देवता आतजिति देवा ता आते इन्दो परि इन्दो इति इन्दो परिष्णुना स्नुना धन्वा धन्वसानौ सानो अव्ये अव्य इत्यव्ये सहस्राधारः सुरभिः सहस्राधारयते सहस्राधारः सुरभिरलब्धः अलब्धः परि परिस्रव स्रव वाजः सातो नृषह्ये वातः सातापिति वातः सातो नृसह्य इति नृसह्ये अरश्मानो ये रथाः अरथा अयुक्ताः अयुक्ता अत्या आसः अत्या आसो न ससृजानासाः ससृजानासा आजौ आजावित्याजौ एते शुक्रासाः शुक्रासो धन्वन्ति सोमाः सोमा देवा आसः देवा आसस्तान् तान् उपः जाता पिबध्यै पिबध्या इति पिबध्यै एवानाः न इन्दो इन्दो अभि इन्दो इति इन्दो अभिदेववीतिम् देववीतिम् परि देववीतिमिति देववीतिम् परिस्रव श्रवणभाः नभो अर्णाः अर्णश्चमूषु चमूष्विति चमूषु सोमो अस्मभ्यं काम्यं बृहन्तं रयिं रजन्तः ददातु वीरवन्तम् वीरवन्तमुग्रम् वीरवन्तमिति वीरवन्तम् उग्रमित्युग्रम् तक्षद्यदि यदि मनासः मनासो वेनातो वाग् ज्येष्ठस्य वा धर्माणि क्षोः क्षोरणीके अनीकयत्यनीके आदि ईमायन् आयन्वरम् वरमा आवशानाः वावशाना जुष्टं पतिं कलशे गावाः गाव इन्दुमितीन्दुम् प्रदानुदः दानुदो दिव्यः दानुदगिते दानोदः दिव्यो दानुपिन्वः दानुपिन्वरतम् दानुपिन्वगिते दानुपिन्वः रतमृताय पवते सुमेधाः इति सुमेधाः धर्मा भुवद्वृजन्यस्य राजाः प्ररश्मिभिः रश्मिभिर्दशभिः रश्मिभिरिति रश्मिभिः दशभिर्भारि दशभिरिति दशभिः भारि भूमेति भूमा पवित्रेभिः पवहमानो नृचक्षा राजा नृचक्षा इति नृचक्षाः राजा देवानामुत उत मर्त्यानामिति मर्त्यानाम् द्विता भुवद्रजिपतेः रजिपतिरिति रजिपतेः रयीणामृतम् ऋतम् भारत् सुभृतम् चारु सुभृतमिति सुभृतम् चार्विन्दोः इन्दुरितीन्दोः अर्वा आङ्गिव श्रवासे अर्वा आनिवेत्यर्वा आन इव श्रवासे सातिमच्छा अच्छेन्द्रस्य इन्द्रस्य वायोः वायोरभि अभिवीतिम् वीतिमर्ष हर्षेत्यर्ष सनाः नः सहस्रा बृहतीः बृहतीरिषाः इषो ओदाः दा भव आसोम सोमद्रविणोवित् द्रविणोवित् पुनानः द्रविणोविदिति द्रविणः वित् पुनानगिति पुनानः देवाव्यो नः देवाव्या अयिते देव अव्याः नः परिषिच्यमानाः परिषिच्यमानाः क्षयम् परिषिच्यमानायते परिषिच्यमानाः क्षयम् सुवीरम् धन्वन्तो सुवीरमिति सुवीरम् धन्वन्त सोमाः सोमा इति सोमाः आयज्यवः सुमतिम् आयज्यवयत्या आयज्यवाः सुमतिम् विश्ववा आराः सुमतिमिति सुमतिम् विश्ववा आराहोता आरः। विश्ववा राजते विश्ववा होता आरोण न दिविजताः दिविजतो मन्त्रतः दिविजतजते दिविजताः मन्त्रता वाजते मन्त्रतः एवादे एव देवदेवता आते देवता आते पवस्व देवता आतजते देवता आहते पवस्व महे महे सोम सोमप्सरहसे सरहसे देवपानाः देवपाणगिति देवपाणाः महश्चिहिते चेद्धे हिष्मसि स्मसि हिताः हिताः समर्ये समर्ये कृधि समर्जते समर्ये कृधि सुष्ठाने सुष्ठाने रोदसी सुस्थाने इति सुस्थाने रोदसी पुनानः रोदसी इति रोदसी पुनानजते पुनानः अश्वो न क्रतः क्रतो वृषाभिः वृषाभिर्युजानः वृषाभिरिति वृषभिः युजानः सिंहः सिंहो न भीमः भीमो मनासः मनासो जवीजान् जवीजानिति जवीजान् अर्वाचीनैः पथिभिः पथिभिर्ये पथिभिरिते पथिभिः ये रजिष्ठाः रजिष्ठा आपहवस्व आपहवस्व पवस्व सोमनसं सोमनसन्नाः न जिन्दो इन्दो इति इन्दो शतं धाराः धारा देवता आताः देवता आता असृग्रन् देवता आता इति देवा आताः असृग्रन् सहस्रं सहस्रहमेनाः येनाः कवयाः कवयो मृजन्ति मृजन्तीति मृजन्ति इन्दो सनित्रम् इन्दो इति इन्दो सनित्रम् दिवः दिव आपहवस्व आपहवस्व पवस्व पुरजेता पुरजेतासि पुरजेतेति पुरः एता असि महतः महतो धनस्य धनस्येति धनस्य दिवो न सर्गाः सर्गा अससृग्रम् अससृग्रमह्नां अह्नां राजा राजा न मित्रं मित्रं प्रमिनाति मिनाति धीराः धीर इति धीराः पितुर्न न पुत्रः पुत्रः क्रतोभिः क्रतोभिर्यतानः क्रतोभिरिति क्रतुभिः यतान आपहवस्व आपहवस्व पवस्व विषे विषे अस्यै अस्या अजीतिम् अजीतिमित्यजीतिम् प्रते ते धाराः धारा मधुमतेः मधुमतेरसृग्रन् मधुमतेरति मधुमतेः असृग्रन् वारान् वारान् यत् यत्पूतः पूतो अत्येषि अत्येष्यव्यान् अत्येषीत्यादि एषि अव्यानित्यव्यान् पवमान पवासे पवासे धाम धाम गोनां गोनां जज्ञानः जज्ञानः सूर्यं सूर्यमपिन्वः अपिन्वो अर्कैः अर्कैरित्यर्कैः कनिक्रतनो अनुपन्थां पन्थामृतस्य ऋतस्य शुक्रः शुक्रो विभासि भास्यमृतस्य अमृतस्य धाम धामेति धाम स इन्द्राय इन्द्राय पवसे पवसे मत्सरवान् मत्सरवान् हिन्वानः मत्सरवाणिति मत्सरवान् हिन्वानो वाचं वाचं मतिभिः मतिभिः कवीनां मतिभिरिति मतिभिः कवीनामिति कवीनां दिव्यः सुपर्णः सुपर्णो वा सुपर्णयते सुपर्णः अवः चक्षि चक्षि सोम सोमपिन्वन् पिन्वन् धाराः धाराः कर्मणा कर्मणा देववीतौ देववीताविति देववीतौ येन्दो इन्दो विष इन्दो इति इन्दो विषकलशं कलशं सोमधानं सोमधानं क्रन्दन् सोमधानमिति सोमधानं क्रन्दन्निः इह सूर्यस्य सूर्यस्योप उपरश्मिं रश्मिमिति रश्मिं तिस्रो वाचाः वाचा ईरयति ईरयति प्रवह्निः वह्निर्ऋतस्य ऋतस्य धीतिं धीतिं ब्रह्माणः ब्रह्माणो मनीषां मनीषामिति मनीषां गावो यन्ति यन्ति गोपातिं गोपातिं पृच्छमानाः गोपातिमिति गोपातिं पृच्छमानाः सोमं सोमै यन्ति यन्ति मतयाः मतयो वावशानाः वावशाना इति वावशानाः सोमं गावाः गावो धेनवाः धेनवो वावशानाः वावशानाः सोमं सोमं विप्राः विप्रा मतिभिः। मतिभिः पृच्छमानाः मतिभिरते मतेभिः पृच्छमाना इति पृच्छमानाः। सोमः सुतः सुतः पूयते पूयते अद्यमानः अद्यमानः सोमे सोमे अर्काः अर्काः सृष्टुभाः त्रिष्टुभः सम् त्रिस्तुभ इति त्रिस्तुभाः सन्नहवन्ते नवन्त इति नवन्ते एवानाः नः सोम सोमपरिषिच्यमानः परिषिच्यमान आपहवस्व परिषिच्यमान इति परिषिच्यमानः आपहवस्व पवस्व पूयमानः पूयमानः स्वस्ति स्वस्तेति स्वस्ति। इन्द्रमावीश आवीश विषबृहता बृहता रवेण रवेण वर्धय वर्धया वाचम् वाचम् जनय जनया पुरन्धिम् पुरन्धिमिति पुरन्धिम् आजागृभिः जागृभिर्विप्राः विप्रा ऋता ऋता मातीनाम् मतीनाम् सोमाः सोमः पुनानः पुनानो आसदत् असदच्चमोषु चमोष्विति चमोषु सपन्दियम् यम् मिथुनासाः मिथुनासो निकामाः निकामा अध्वर्यवाः निकामा इति निकामाः अध्वर्यवो रथिरासाः रथिरासः सुहस्ताः सुहस्ता इति सुहस्ताः सपोनानः पुनान उप उपसूरे सूरेण न धाता धातोभे ओभे उभे अप्राः उभे यत्युभे अप्रा रोदासि रोदासि वि रोदासि इति रोदासि विषः स आवह आवरित्या आवह प्रियासीत् चिद्यस्य यस्य प्रियसासाः प्रियसासा ऊती ऊती सः स तु धनम् धनम् कारिणे कारिणेन न प्रयंसत् यं सतति यं सत् सवर्धिता वर्धिता वर्धानः वर्धानः पूयमानः पूयमानः सोमाः सोमो मेध्वान् मेध्वान् अभि अभिनाः नो ज्योतिषा ज्योतिषावीत् आवीदित्या आवीत् येन आनः पूर्वे पितरः पदज्ञाः स्वर्विद अभि स्वर्विद इति स्वहाविदाः अभिगाः गा अद्रिम् अद्रिमुष्णन् उष्णन्नित्युष्णन् अक्रान् समुद्रः समुद्रः प्रथमे प्रथमे विधर्मन् विधर्मन् जनयन् विधर्मन्निति विधर्मन् जनयन् प्रजाः प्रजा भुवनस्य प्रजा इति प्रजाः भुवनस्य राजा राजेति राजा वृषा पवित्रे पवित्रे अधि अधिसानौ सानो अव्ये अव्ये बृहत् बृहत् सोमाः सोमो वावृधे वावृधे सुवानः ववृध इति ववृधे सुवान इन्दोः इन्दुरितेन्दोः महत्तत् तत्सोमाः सोमो महिषः महिषश्चकार चकारापाम् अपां यद् यद्गर्भाः गर्भो वृणीत अवृणीत देवान् देवानिति देवान् अदधादिन्द्रे इन्द्रे पवहमानः पवहमान ओजाः ओजो जानयत् अदानयत्सूर्ये सूर्ये ज्योतिः ज्योतिरिन्दोः इन्दुरितेन्दोः मत्स्ये वायुम् वायुमिष्टये इष्टये राधासे राधासे च मत्स्ये मत्स्ये मित्रावरुणा मित्रावरुणा पूयमानः पूयमानयते पूयमानः मत्स्य शर्धाः शर्धो मारुतम् मारुतम् मत्स्ये मत्स्ये देवान् देवान् मत्स्ये मत्स्य द्यावा पृथिवी द्यावा पृथिवी देवा द्यावा पृथिवी इति द्यावा पृथिवी देव सोमा सोमेति सोमा ऋजुः पवस्व पवस्व वृजनस्य हन्ता हन्ताप अपामी इवाम् अमी इवाम् बाधमानः बाधमानो मृधाः मृधश्च चेति च अभिश्रीणन् प्रजाः अभिश्रीणन्नित्यभिश्रीणन् पयः पयासा पयासाभि अभिगोनाम् गोनामिन्द्रस्य इन्द्रस्य त्वं तव तपः भजं भजं सखा आजः सखा आय इति सखा आजः मध्वः सूदं सूदं पवस्व पवस्व वस्वाः वस्व उत्सं उत्सं वीरं वीरं च नः आपः पवस्व भगं च चेति च स्वरस्वेन्द्राय इन्द्राय पवहमान इन्दो रजिम् इन्दो इति इन्दो रजिम् च नः आपः पवस्व समुद्रादिति समुद्रात् सोमः सुतो धारायात्याः अत्यो न हित्वा सिन्धुः सिन्धुर्न निम्नमभि अभिवाजी वाज्यक्षाः अक्षारित्यक्षाः आयोनिं योनिं वन्यं वन्यमसदत् असदत् पुनानः समिन्दोः इन्दुर्गोभिः गोभीरसरत् असरत्सं समद्भिः अद्भिरित्यद्भिः एतस्यः स्यते ते पवत इन्द्र सोमाः सोमश्चमूषु धीराः उशते तवस्वानिति तवस्वान् स्वर्चक्षारथिरः स्वश्चक्षा इति स्वाः चक्षाः रथिरः सत्यशुष्मः कामाः सत्यशुष्म इति सत्याशुष्मः कामो न यः यो देवयतामसर्जि देवयतामिति देवयताम् असर्जेत्यसर्जि एष प्रत्नेन वजासा पुनानस्थिरः स्थिरो वर्पांसि दुहितुः दुहितुर्दधानः दधान इति दधानः वसा आनः शर्म त्रिवरोधमप्सु त्रिवरोधमिति त्रिवरोधम् अप्सु होते एव अप्स्वित्यप्सु होते एव याति होते वेति होता इव याति समानेषु रेभन्निति रेभन् नूनाः नस्त्वं त्वं रथिरो देव सोम परिस्रव चम्वोः पूयमानः पूयमानयति पूयमानः अप्सु स्वादिष्ठः अप्स्वित्यप्सु स्वादिष्ठो मधुमान् ऋतावा मधुमानिति मधुमान् ऋतावा देवः ऋतवे देवो न यः सविता सत्यमन्वा सत्यमन्वेति सत्यमन्वा अभिवायुं वायुं वीत्यर्ष अर्षा गृणानो ओभि अभिमित्रावरुणा पूयमानः इति पूयमानः अभिनरं नरं धीजवानं रथेष्ठां धीजवानमिति धीजवहनं रथेष्ठामभि रथेस्थामिति रथेस्थाम् अभीन्द्रम् इन्द्रं वृषाणं वज्रबाहुमिति वज्रबाहुम् अभिवस्त्रा सुवसनान्यर्ष सुवसनानीति सुवसनानि अर्षाभि अभिधेनोः धेनोः सुदुघाः पूयमानः सुदुघा इति सुदुघाः पूयमानजिति पूयमानः अभिचन्द्रा भर्तावेनः नो हिरण्याभि अभ्यश्वान् अश्वान् रथिनो देव सोमेति सोम अभीनाः नो अर्ष दिव्या वसोऽन्यभि अभिविश्वा पार्थिवा पूयमानगिति पूयमानः अभियेन येन द्रवीणमश्नवा आमाभि अभ्या आर्षेयम् जमदग्निवन्नाः जमदग्निवदिति जमदग्निवत् न जटिः नः अया पवस्वैना येना वसोऽणि मांश्चत्वे इन्दो सरसि इन्दो इति इन्दो सरसि प्रधन्व धन्वेति धन्व ब्रध्नश्चित् चिदत्र अत्र वाताः वातो न जूतः पुरुमेधाश्चित् पुरुमेध इति पुरुमेधाः चित्तकः पे तकावे नरं दातिति दात् उतनाः न येना पवया पवस्वाधि। अधिश्रुते श्रुते श्रवाय्यस्य तीर्थे तीर्थजति तीर्थे षष्टिं सहस्रा नैगुतो वसोऽनि वृक्षं न पक्वं धूनुवद्रणाय रणायेति महीमे इमे अस्य इमे इति मे अस्य वृषनाम शूषे मांशत्वे शूषे इति शूषे मांशत्वे वा वृषहणे वा वधत्रे इति वधत्रे अश्वा आवयन् निगुतस्नेहयात् निगुतगिति निगुताः स्नेहयच्च चाप अपामित्रान् अमित्रान् अपाचिताः अचितो अचेतः इत इतीतः सान्त्रे त्रे पवित्रा वितहतान्येषि वितहतानि दिवे तहतानि एष्यनो अन्वेकम् एकम् धावसि पूयमानजते पूयमानः असि भगाः भगो असि दात्रस्य दातासि असि मघवा मघवद्भ्यः मघवेति मघवा मघवद्भ्य इन्दो मघवद्भ्य इति मघवद्भ्यः इन्दो इति इन्दो एष विश्वविदिति विश्ववित् पवते मनीषी सोमाः सोमो विश्वस्य भुवनस्य राजा राजेति राजा द्रप्साम् ईरयन् विरथे विरथेष्विन्दोः इन्दुर्वे वारमव्यम् अव्यम् समजाति अतिः यातीति याति इन्दुम् रिहन्ति महिषा अरब्धाः परे रेभन्ति कवयो न गृध्राः गृध्रा इति गृध्राः हिन्वन्ति धीरा दशभिः क्षिपाभिः दशभिरिति दशभिः क्षिपाभिः समञ्जते अञ्जते रूपमपां रसेनेति रसेन त्वजा वयं पवहमानेन सोम भरे कृतं विचिनुयाम शश्वतिति शश्वहत् तन्नो मित्रो वरुणो मामहन्तामदीतिः सिन्धुः पृथिवी उत द्यौः अभिनाः नो वाजसातामं रयिम् वाजसातामपिते वाजसातामं रयमर्ष हर्ष पुरस्पृहमिते पुरस्पृहम् इन्दो सहस्राभर्णसम् इन्दो इतीन्दो सहस्राभर्णसं तु विद्युम्नं सहस्राभर्णसमिति सहस्राभर्णसं तु विद्युम्नं विभ्वासहम् तु विद्युम्नमिति तु विद्युम्नं विभ्वसहमिति विभ्वासहम् परिष्यः शशोबानः स्वानो अव्ययं रथेन न वर्म अव्यतेत्यव्यत इन्दोरभि अभितृणा आहितः हितो हि यानो धाराभिरक्षाः अक्षारित्यक्षाः परिष्यसो बाणो अक्षा इन्दोः अक्षारित्यक्षाः इन्दुरव्ये अव्ये मदच्युत इति मदच्युतः धारायः य ऊर्ध्वः ऊर्ध्वो अध्वरे भ्राजान नैति एति गव्ययोः गव्ययुरिति गव्ययोः स हि त्वं देव शश्वाते वसो मर्ता आय दाशुषे दाशुषे इन्दो सहस्रिणम् इन्दो इतीन्दो सहस्रिणम् रजिं शतात्मानं विवाससे शतात्मानमिति शता आत्मानं विवाससेति विवाससे वयन्ते अस्य वृत्रहन् वसो वस्वाः वसो इति वसो वस्वः पुरस्पृहजते पुरस्पृहाः नेरिष्ठतमा इषः नेरिष्ठतमा इति नेरिष्ठतमाः इषः श्यामा सुम्नस्य अध्रिगो इत्यध्रिगो द्विर्यं यं पञ्च स्वजाशसं स्वदा आरः। स्वजाससमिति स्वाजहसम् सुता आरो अद्रिसंहतम् अद्रिसंहतमित्यद्रिसंहतम् प्रियमिन्द्रस्य काम्यं प्रस्नापयन्त्योर्मिणम् प्रस्नापयन्तीति प्रस्नापयन्ति ऊर्मिणमित्योर्मिणम् परित्यं त्यं हर्यतं हर्यतं हरिं हरिं बभ्रुं बभ्रुं पुनन्ति पुनन्ति वारेण वारेणेति वारेण यो देवान् देवान् विश्वान् विश्वान् इत् इत्परि परिमतेन मतेन सह गच्छाति गच्छतीति गच्छाति अस्य वाह वो हि ह्यवहसा अवसा पान्ताः पान्तो दक्षसाधानम् दक्षसाधानमिति दक्षसाधानम् यः सूरिषु सूरिषु श्रवाः श्रवो बृहत् बृहद्दधे दधे स्वाहा स्वा अर्णा न हर्यतः हर्यत इति हर्यतः वा यज्ञेषु यज्ञेषु मानवी मानवी इन्दोः मानवी इति मानवी इन्दुर्जनिष्ठ जनिष्ठ रोदसी रोदसी इति रोदसी देवो देवी देवी गिरिष्ठाः देवी इति देवी गिरिष्ठा अस्रेधन् गिरिस्था इति गिरिस्थाः अस्रेधन्तं तन्तो विश्वनि तु विश्वनीति तु विश्वनी इन्द्राय सोमपादावे वृत्रघ्ने परि वृत्रघ्न इति वृत्रघ्ने परिः सिच्यसे सिच्यस इति सिच्यसे नरेः च दक्षिणावते दक्षिणावते देवाय दक्षिणावत इति दक्षिणावते देवाय सदनासदे सदनसदजति सदनसदे ते प्रत्नासाः प्रत्नासो व्यष्टिषु व्यष्टिषु सोमाः व्यष्टिष्विति उष्टिषु सोमाः पवित्रे पवित्रे अक्षरन् अक्षरन्नित्यक्षरन् अपप्रोथन्तः सनुतः अपप्रोथन्त इत्यपप्रोथन्तः सनुतर्हुरश्चिताः हुरश्चितः प्रातः हुरश्चित इति हुरः चिताः प्रातस्तान् प्रातरिति प्रातः तान् अप्राचेतसः अप्राचेतसजित्यप्रचेतसः तं साखायः सखाय पुरोरुचम् पुरोरुचम् यूयम् पुरोरुचमिति पुरः रुचम् यूयम् वयम् वयम् च सूरजाः सूरज इति सूरजाः अश्याम वाजः गन्ध्यम् वाजगन्ध्यम् सनेम वाजगन्ध्यमिति वाजगन्ध्यम् सनेम वाजः पस्त्यम् वाजः पस्त्यमिति वाजपस्त्यम् आहर्यताय हर्यताय धृष्णवे धृष्णवे धनोः धनुस्तन्वन्ति तन्वन्ति पौंस्यम् पौंस्यमिति पौंस्यम् शुक्रां वहयन्ति वयं च सुहुराय असुहुराय निर्निजम् निर्निजम् विपाम् निर्निजमिति निजम् विपामग्रे अग्रे महीयुवाः महीयुवयुते महीयुवाः अध क्षपा क्षपा परिष्कृतः परिष्कृतो वाजा अहन् परिकृतजिति परिकृतः वाजा अभि अभिप्र प्रगाहते गाहत जतिः गाहते यदि विवस्वतः विवस्वतो धियाः धियो हरिं हरिं हिन्वन्ति हिन्वन्ति जातः वे जाता वयति जातः वे तमस्य अस्य मत्यजामसि मत्यजामसि मदाः मदो यः इन्द्रपातः मः इन्द्रपाता मयते इन्द्रपातः मः यङ्गावाः गावा आसभिः आसभिर्दधुः आसभिरित्यासभिः दधुः पुरा पुरा नूनं नूनं च सूरजाः सूरज इति सूरजाः तङ्गाथाया गाथाया पुराण्या पुराण्या पूनानं पुराणमभि अभ्यानोषत अनोषतेत्यहनोषत उतो गृहपन्त उतो इत्युतो कृपन्त धीतजाः धीतजो देवानां देवानां नाम बिभ्रातीः बिभ्रातीरिति बिभ्रातीः तमुक्षमाणम् उक्षमाणमव्यये अव्यये वारे वारे पुनन्ति पुनन्ति धर्णसिं धर्णसिमिति धर्णसिं दूतन्न न पूर्वचित्तजे पूर्वचित्तज आशा आहसते पूर्वचित्तज इति पूर्वचित्तजे आशा आहसते शासते मनीषिणाः मनीषिणचते मनीषिणाः सपोनानः पुराणो मदिन्तः मः मदिन्तामः सोमाः मदिन्तामजिते मदिन्तामः सोमश्चमोषु चमोषु सीदति सीदतीति सीदति पशौ न रेताः रेता आदधात् आदधत्पतिः। आदददित्या दधात् पतिर्वचस्यते वचस्यते धिजः धिज इति धिजः समृज्यते मृज्यते सुकर्माभिः सुकर्माभिर्देवः सुकर्माभिरिति सुकर्मभिः देवो देवेभ्यः देवेभ्यः सुतः सुत इति सुतः विदेयत् यदा आसु आसु सन्ततिः सन्ततिर्महीः सन्ततिरिति सान्ततिः महीरपः अपो विगाहते गाहत इति गाहते सुत इन्दो इन्दो पवित्रे इन्दो इति इन्दो पवित्र आनभिः आनभिः नृभिर्यतः नृभिरिति नृभिः यतो विनीजसे नीजस इति नीजसे इन्द्राय मत्सरिन्तामः मत्सरिन्तामः शमोषु मत्सरिन्तामजते मत्सरिन्तामः शमोष्वानि आनि निषीदसे सीदसेति सीदसे अभिनवन्ते नवन्ते अद्रुहाः अद्रुहः प्रियम् प्रियमिन्द्रस्य काम्यम् वत्सन्न न पूर्वे पूर्व आयुहुनि आयुहुनि जातम् जातम् रिहन्ति रिहन्ति मातराः मातर इति मातराः पुनान इन्दो इन्दवाभार इन्दो इति इन्दो आभार भर सोम सोमद्विबर्हासम् द्विबर्हासम् रयिम् द्विबर्हासमिति द्विबर्हासम् रयिमिति रयिम् त्वम् वसोऽनि वसोऽनि पुष्यसि पुष्यसि विश्वानि विश्वानि दाशुषाः दाशुषो गृहे गृह इति गृहे त्वम् धियम् धियम् मनोयुजम् मनोयुजम् सृज मनोयुजमिति मनः युजम् सृजा वृष्टिम् वृष्टिन्न न तन्यतुः तन्यतुरिति तन्यतुः त्वम् वसोऽनि वसोऽनि पार्थिवा पार्थिवा दिव्या दिव्या च सोम सोम पुष्यसि पुष्यसीति पुष्यसि परीते ते जिज्ञुषाः जिज्ञुषो यथा यथा धारा धारा सुतस्य सुतस्य धावति धावतीति धावति ब्रह्ममानावि व्या अव्ययम् अव्ययम् पारम् पारम् वाजीव वाजीव सानसिः वाजीवेति वाजीव सानसिरिति सानसिः क्रत्वे रक्षाय रक्षाय नः नः कवे कवे पवस्व पवस्व सोम सोमधाराय धारजेति धाराय इन्द्राय पातावे पातावे सुतः सुतो मित्राय मित्राय वरुणाय वरुणाय च चेति च पवस्व वाजसातामः वाजसातामः पवित्रे वाजसाताम इति वाजसातामः पवित्रे धाराय धाराय सुतः सुत इति सुतः इन्द्राय सोम सोम विष्णावे विष्णावे देवेभ्यः देवेभ्यो मधुमत्तमः मधुमत्तम इति मधुमत्तमः त्वाम् रिहन्ति रिहन्ति मातराः मातरो हरिम् हरिम् पवित्रे पवित्रे अद्रुहाः अद्रुह इत्यद्रुहाः वत्सम् जातम् जातम् न धेनवाः धेनवः पवमान पवमान विधर्मणि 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 पवमानमहि महिश्रवाः श्रवश्चित्रेभिः चित्रेभिर्यासि यासि रश्मिभिः रश्मिभिरिति रश्मिभिः शर्धन्तमांसि तमांसि जिघ्नसे जिघ्नसे विश्वानि विश्वानि दाशुषाः दाशुषो गृहे गृह इति गृहे त्वं द्यां च महिव्रता महिव्रत पृथिवीं महिव्रते ते महिव्रत पृथिवीं चाति अतिः जभ्रिषे जभ्रिष इति जभ्रिषे प्रतिद्राविं द्राविमः मुञ्चथाः अमुञ्चथा पवहमान पवमान महित्वना महित्वनेति महित्वना। हरिः ओम्। इति सप्तमाष्टके चतुर्थोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் கணிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திகதர்மம்.org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய ஜெயசங்கரா.